प्रातः स्मरामि ललिता वदनारविन्दं बिम्बाधरं पृथुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं मृगमदोज्ज्वलफालदेशम् तर्भजामि ललिता भु भुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्यां माणिक्यहेमवलयाङ्गदशोभमानां चापकुसुमेषु शृणीर्धदाना प्रातर्नमामिलिता चरणारविन्दं भक्तेष्टदाननिरतं भव सिन्धुपोतं पद्मासनादिसुरनायकपूजनीयं पद्माङ्कुशध्वज सुदर्शनलाञ्छनाढ्यम् प्रातस्थुवे परशिवां ललितां भवानीं त्रयन्तवेद्यविभवां करुणानवद्यां विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विद्येश्वरीं निगमवाङ्मनशान्तिदूराम् प्रातर्वदा मिलते तव पुण्यनामा कामेश्वरीति कमलेति महेश्वरीति श्री शांभवीति जगतां जननि परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यश्लोकपञ्चकमिदो ललिताम्बिकायः सौभाग्यदं सुललितं पठति प्रभाते। तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम्